स्नानं समर्पयामि। तदनन्तरे धूर्वोदकस्नानम्। ओम काण्डात् काण्डारोहन्ते पुरुषा येन दूर्वेण सहस्रेण च काण्डात् काण्डारोहन्ते पुरुषा तेन देवताभ्यो नमः। सुप्रीता वरदा भवन्तोर्ब्रुवन्तः। काण्डात् काण्डारोहन्ते पुरुषा परा येनेन धूर्वेण सहस्रेण च ततवरसिद्धिविनायकदेवताभ्यो नमः। इति काण्डोदकस्नानं समर्पयामि। त्रिधलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधम् एकविंशतिपत्र्याभिषेकपूजानिं समर्पयामि। त्रिधलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्नपापसंहारम् एकबिल्वं शिवार्पणं वरसिद्धिविनायकदेवताभ्यो नमः। पत्रिपूजानिं समर्पयामि। तदनन्तरे हिरण्योदकस्नानम्। वरसिद्धिविनायकदेवताभ्यो नमः। इति हिरण्योदकस्नानं समर्पयामि। तदनन्तरे रूपाय बिल्लल सुप्रीता सुप्रसन्ना वरदा भवन्तोर्ब्रुवन्तः। वरसिद्धिविनायकदेवताभ्यो नमः। नानाविध फलरस नानाविध फलामृत सहित